समलं परिपूर्णचन्द्रा बिम्बानुकारिकनकोत्तमकान्तिकान्ताम् अद्भुतं प्रथमा तरुसा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भृगुणीकरालाम् मुद्यां च सङ्गसुन्दरसच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तदेव चित्रम् केचिव्यते हि कुपितान्तकदर्शनेन प्रसीद परमा भवति भवाय सदियो विनाशशिको भवति कुलानि विज्ञातमेतदधुनैव यजस्तमेता नीतं फलं सुविपुलं महिषासुरस्य तेषां मदा जनपदेषु जनानि तेषां यशांसि धर्मवर्गः धन्यास्त एव निभृतात्मज भृत्युदारा येषां सदा यदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्म हण्यत्यादतः प्रतिदिनं सुकृतिः करोति।